मनः च शिवसङ्कल्पस्तु यते चतो गीतं च यतो चातो पर्यातने किञ्जनो कर्मो कीयते तनमो मनः शिवसङ्कल्पस्तु येन रङ्गूते भुवनं भविमितते सर्वे येन यज्ञते समी हसो तनमो मनः शिवसङ्कल्पस्तु तनमो यते रथो निवारो शिवो प्रिया मनो तनमः मने शिवसङ्कल्पस्तु रुदारधिसः चौविसनो इवाचो ज्येष्ठान च तन्मे मनोतो एते च गामस रुद्रं पाठे सहस्रपातं भूते सर्वोच्चोऽसियतो स इव कायते च तने सविहसे सङ्कल्पस्तु पुरघं च इवतो भाव्यं च उमानो एवदं हिमतो जुषं विश्वे च भूतानि ते च विदधोपादं ततो विश्वं अभिततो विजं च विजनो अधीयतं च तनमः सङ्कल्पस्तु पुरखं सजातो अत्यधिपश्चमो विरथो पुरखं तनमः संभियतो पुरखं पुरख व्यापं ग्रामे येन तस्मात् च समीयस जिज्ञरे छन्दाग्वं जिज्ञे तथा जयत च तस्मा अज्यं च चोदि धीयत च आरवय च सङ्कल्पस्तु नाभ्यं च अधिसमि हसो सर्वे पादं भूते भूतान लोकान अल्कपितं च पुरखाः विवेशं विदेयज्ञे वासो इमानो च समी हसो देवी इतं पुरखान च समीकसे रुद्रं च येन च वासिता तानि धर्माणि वर्धं येन हनाके महिमं स चन्द्रो यते पुरवो साति सम्मि हसे देवायतो पीतकं विवासो च सतदीपतं वितवे रोचतं विश्वं विश्व सर्वे तस्य च त्वं दिव्यमिमतो तनमे जागिरो वेदं पुरगान च माहितो च देवे गिरे च सवा पुरगं तमे विश्वे न्यायं च पन्थ विश्वे च विश्वे ते प्रजाविते च विश्वं अंश च बहुलं विजायते तस्य योनिनः धीरा धीरं च विश्वयो देवे आपितो येन देवानि पुरोहितं पूर्वे येन दोभते जातो नमोरुच्यतं तस्मात् चोरिगच्छो इहता चो विद्वं च तम्मिकसेरुतं तस्यात् च एते कलगं वस्य नक्त्राणि तस्य रूपमालं सर्वे लोकं इवानि च
तथे हरि ओम च श्री विश्वं विमो गणेश शङ्करं एकवीरो शतसेन च आजं च स्वामी खसो एते इवितं तस्य तस्मात् च त्रिगुणं हितकारणे तस्य ततो ज्ञेन तदे जायतो च रधिरं इवाको च यदे च गणे गणाचार्यति मानो बृहस्पति परिधियं रथे क्षमो च विवारो तस्सं अपवितो तसेयुदं रथाना तहिवितं तस्मात् च वीते सहस्राणि उग्रभावि वीरो अभिसहोजं जिज्ञासं गोविन्द च धीचं धीधरो च एता रथानां च रथा अतिसीमाविता तते अरुणा गोसामिकसे गोविन्द भावः एते च प्राणो यसहे जातं अनु द्रियं अनारं विच अभिगोत्राणि सहसा गमि च दधो एवीरं सत्रचन्द्रो पूर्णातो च युद्धे सैनं अपवीत च इन्द्रे अर्षं नेततस्य च सोमाग्वं देवेशि च जनयं मरुतो च इह वीरो इन्द्रं विष्णवे अत्यचं मरुता समाखिसे तेनै च एते ऊढं मम मे च मनोग्वं च एते प्रजापति वीरो मनवचो एते च समीकसे च तस्सं ऊर्ध्वमनो च समी मनोग्वं एते व्याजो